सदा सत्सर्वं शक्त्या स्वया त्रिगुणया परिपाति विश्वं संहृत्य कल्पसमये रमते तथैका तां सर्वविश्वजननीं मनसा स्मरामि। ॐ सृष्टो या सर्गरूपा जगदवनविधौ पालिनी या च रुद्री संहारे चापि यस्या जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मध्यमाथो तदनु भगवती वैखरी वर्णरूपा तस्मद्वाचं प्रसन्नादिति हरिगिरिसा राधिकालं करोतु। ॐ खड्गं चक्रं गदेषु चाप परिघां शूलं भुसुण्डिं शिरः शङ्खं सन्दधतीं करे स्त्रीनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमस्य पाकदशनां सदे महाकालिकां यामस्तुभ्यैति हरौ कमलजो हन्तुं मधुं कैतवम्। ॐ अध्यस्रक्परसं गदेषु पुलिसं पद्मं धनुष्पुण्डिकां दण्डं शक्तिमसिं च चर्मजयं घण्टां सुराभाजनं सुलङ्पाश सुदर्शने च दधतीं हस्तै प्रसन्नाननां सर्वेश्वरि भामग्निमिह महालक्ष्मीं सरोजस्थिताम्। ॐ घण्टासुराहलानि शङ्खमुसले चक्रं धनुसायकं हस्ताभ्यर्दधतीं अनन्त विलसज्जीतां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा दुर्गामन्त्र सरस्वतीमनुभजे शुम्भादिध्यक्षादिने। ॐ देवी त्रयी भगवती भवभावनाय वाक्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिल शास्त्रसारा दुर्गासि दुर्गा भवसागर गौरसंज्ञा। ॐ देव्यायया तममिदं जगदात्मसंज्ञा निःशेष जगगण शक्ति समूहमूर्त्या कामम्बिकामखिलदेव महर्षिपूज्यां अज्ञानतात्मा विदधातु शुभानि स्थानः यस्याः प्रभावमतुलं भगवानलङ्को ब्रह्माहरस्य नहि वक्तुमलं बलं च सा चण्डीकाखिल जगत्परिपालनाय नाशाय चासुरभयस्य मतिं करोतु या श्रीभयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतध्यां हृदयेषु बुद्धि श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां स्वां नमात्मा परिपालय देवी विश्वम्। देवी प्रपन्नास्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम्। परमेश्वरि देवी चराचरस्य आधारभूता जगतस्त्वमेका महि स्वरूपेण यतः स्थितासि ममां सदुपस्थितया त्वेत काव्याज्यते कृष्णमलङ्घ्य विद्ये त्वं वैष्णवी शक्तिरनन्तविद्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्ताः समदवीभदाः श्रियः समस्ताः सबला जवस्तु द्वैपया पुरीतमं वैतत् कापिष्टुतिस्तव्य पराप्रोक्तिः सर्वभूता यदा देवी सर्गमुक्तिप्रदायिनी त्वं स्तुते स्तुते कामा भवन्तु फलभक्तयः सर्वस्य बुद्धिरूपेण जनस्य भूसंस्थितिः सर्गापवर्गदे देवी नारायणि नमस्तुते। सृष्टिस्थिति विनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमस्तुते। पराकाष्ठादिरूपेण परिणाम प्रदायिने विश्वस्योपरतो शक्ते नारायणि नमस्तुते। शरणागत दिनार्थ परित्राणपरायणे। सर्वस्यान्ति हरे देवी नारायणी नमस्तुते। ओम उद्यद्भानु सहस्रकान्ति वरुणाक्षमां शिरोमालिकां रक्तालिप्तमयधरां जपवतीं विद्यामभिधिं बलां हस्ताब्जं त्रिनेत्र विलसत्पक्षारविन्दश्रियं करिं बद्धायिमां रत्नमुकुटां वन्दे रवीन्द्रस्थितां। ओं दुर्गेश्वरा हरसे इतिमशेषजन्तोः सृष्टेश्वरामशिव शुभां ददासि। ओं बालरविद्योतिमिन्दुक्रीडां तुङ्गपूजां नयनाक्षयुक्तां मेरमुखीं वरदां कुशदासां विधिवरां प्रभजे भुवनेश्वरीम्। ओं कालाभ्राभां कटाक्षै रविकुलभयदां मौलिमध्येन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशुगमपि परैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पुरयन्तीं ध्याय दुर्गां जयाख्यां त्रिधस्परिवृतां सवितां सिद्धिकामये। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ओम शरणागत दीनार्त परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमस्तुते। ओं सर्व मंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। ओं सर्व बाधा विनिर्मुक्तो धन धान्य सुतान्वित मनुष्यो मत्प्रसादेन भविष्यति न संशय। ओं मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। आवाहनं न जानामि न जानामि पूजनं पूजा कर्म न जानामि क्षम्यतां परमेश्वरी। त्वमेव माताश्च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। बोलो सोनसरी माता की।